बोलो गुरुदेव भगवान की जय। प्यारे कृष्ण कन्हैया लाल की जय। श्री राधा कृष्णाभ्याम नमः। श्रीमद्भागवते एकादश स्कंधे अथ अष्टाविंशो अध्यायः। श्री भगवानुवाच परस्वभाव कर्माणि न प्रशंसेन्न गर्हयेत् विश्वमेकात्मकं पश्यन् प्रकृत्या पुरुषेण च परस्वभाव कर्माणि यः प्रशंसति निन्दति स आशुभ्रश्यते स्वार्थात् असत्यभिनिवेशतः तैजसे निद्रयापन्ने पिण्डस्थो नष्टचेतनः मायां प्राप्नोति मृत्युं वा तद्वन्नार्थदृक्पुमान् किं भद्रं किमभद्रं वाद्वैतस्य वस्तुनः कियत् वाचोदितं तदनृतं मनसाध्यात्मेव च छाया प्रत्याह्वया भासा ह्यसन्तोऽप्यर्थकारिणः एवं देहादयो भावा यच्छन्त्यां मृत्युतो भयम् आत्मैव तदिदं विश्वं सृजति प्रभुः त्रायते त्राति विश्वात्मा ह्रियते हरितीश्वरः तस्मान्न ह्यात्मनोऽन्यस्माद् अन्यो भावो निरूपितेयं त्रिविधा निर्मूला भातिरात्मनि इदं गुणमयं विद्धि त्रिविधं मायया कृतम् एतद् विद्वान् मदुदितं ज्ञानविज्ञाननैपुणं न निन्दति न च स्तौति लोके चरति सूर्यवत् प्रत्यक्षेणानुमानेन निगमेनात्मसंविदा आद्यन्तवद् सज्ञात्वा निस्सङ्गो विचरेदिह। श्री उद्धव उवाच नैवात्मनो न देहस्य संसृतिर्द्रष्टृदृश्ययोः अनात्मस्वदृशोरीस् कस्य स्यादुपलभ्यते आत्मा व्ययो गुणः शुद्धः स्वयं ज्योतिर्नावृतः अग्निवद्दारुवच्चिद्देहः कस्येह संसृतिः। श्री भगवान उवाच यावद् देहेन्द्रियप्राणैरात्मनः सन्निकर्षणं संसारः फलवांस्तावद् पार्थोऽप्यविवेकिनः अर्थे ह्यविद्यमानेऽपि संसृतिर्न निवर्तते ध्यायतो विषयानस्य स्वप्नार्थागमो यथा ह्यप्रतिबुद्धस्य प्रश्वापो बहुअनर्थभृत् स एव प्रतिबुद्धस्य न वै मोहाय कल्पते शोकहर्षभयक्रोध लोभमोहस्पृहादयः अहङ्कारस्य दृश्यन्ते जन्म मृत्युश्च नात्मनः देहेन्द्रियप्राणमनोभिमानो जीवोऽन्तरात्मा गुणकर्ममूर्तिः सूत्रं महानेत्युर्देव गीतः संसाराधावति कालतन्त्रः
अमूल्य में तद बहुरूप रूपितं मनोवचः प्राण शरीर कर्म ज्ञानासीनोपासनयासितेन छित्त्वा मुनिर्गां विचरत्य तृष्णः ज्ञानं विवेको निगमस्तपश्चा प्रत्यक्षमैतिह्यमथानुमानम् आद्यन्तयोरस्य यदेव केवलं कालश्च हेतुश्च तदेव मध्ये यथा हिरण्यं स्वकृतं पुरस्तात् पश्चाच्च सर्वस्य हिरण्मयस्य तदेव मध्ये व्यवहार्यमाणं नानापदेशैरहम् अस्य तद्वत् विज्ञानमेतत्त्रियवस्थमङ्गगुणत्रयं कारणकार्यकर्तृ समन्वयेन व्यतिरेकतश्च येनैव तुर्येण तदेव सत्यं न यत् पुरस्तादुतयन्न पश्चाद् न मध्ये च तन्न व्यपदेशमात्रम् भूतं प्रसिद्धं च परेण यद् यत् तदेव तत् स्यादिति मे मनीषा अविद्यमानोऽप्यवभासते यो वैकारिको राजससर्ग एषः ब्रह्म स्वयं ज्योतिरतो विभाति ब्रह्मेन्द्रियार्थात्मविकारचेत्रम् एवं स्फुटं ब्रह्म विवेकहेतुभिः परापवादेन विशारदेन छित्त्वा आत्मसन्देहम् उपारमेत स्वानन्दतुष्टोऽखिलकामुकेभ्यः नात्मा वपुः पार्थिवमिन्द्रियाणि देवाह्यशुर्वायुजलं हुताशः मनोन्मात्रं धिषणा च सत्त्वं अहङ्कृतिः खं चितिरर्थसाम्यं समाहितैकः करणैर्गुणात्मभिर्गुणो भवेन्मत्सुविविक्तधाम्नः विक्षिप्यमाणैरुतकिं नु दूषणं घनैरुपेतैर्विगतैरवेः किं यथा नभो वायव्यन्लाम्बुभूगुणैर्गतागतैर्वर्तुगुणैर्न सज्जते तथाक्षरं सत्त्वरजस्तमोमलैरहं मतेः संसृतिहेतुभिः परं तथापि संगः परिवर्जनीयो गुणेषु माया रचितेषु तावत् मद्भक्तियोगेन दृढेन यावत् रजो निरस्येत मनः कषायः यथा मयोषाधु चिकित्सितो नृणां पुनः पुनः सन्तुदति प्ररोहन् एवं मनोपक्वकषाय कर्म कुयोगिनं वेद्यति सर्वसङ्गं कुयोगिनो ये विहितान्तरायैर्मनुष्यभूतैस्त्रिदशोपसृष्टैः ते प्राक्तनाभ्यासबलेन भूयो युञ्जन्ति योगं न तु कर्मतन्त्रं करोति कर्म क्रियते च जन्तुः केनाप्यसौ चोदित आनिपातात् न तत्र विद्वान् प्रकृतौ स्थितोऽपि निवृत्ततृष्णः स्वसुखानुभूत्या तिष्ठन्तमासीनमुत्व्रजन्तं श्यानमुक्षन्तं तन्तम् अन्नं तिष्ठन्तमासीनमुत्व्रजन्तं श्यानमुक्षन्तमदन्तमन्नं स्वभावमन्यत् किमपीहमानम् आत्मानमात्मस्थमतिर्न वेद यदि स्म पश्यत सदिन्द्रियार्थं नानानुमानेन विरोधमन्यत् न मन्यते वस्तुतया मनीषी स्वाप्नं यथोत्थाय तिरोदधानं पूर्वं गृहीतं गुणकर्मचित्रम् अज्ञानमात्मन्यविविक्तमङ्ग निवर्तिते तत् पुनरीक्ष्यैव न गृह्यते नापि विसृज्य आत्मा
यथा हि भानोरुदयोर्चक्षुषां तमो निहन्यान् तु शतविधत्ते एवं समीक्षा निपुणा सती में हन्यात्तमिश्रं पुरुषस्य बुद्धे एष स्वयं ज्योतिरजो प्रमेयो महानुभूतिः सकलानुभूतिः एको द्वितीयो वचसां विरामे येने सीता वागशवश्चरन्ति एतावानात्मसम्मोहो यद्विकल्पस्तु केवले आत्मनृते स्वमात्मानम् अवलम्बो न यस्यहि यन्नामाकृतिभिर्ग्राह्यं पंचवर्णं बाधितं व्यर्थेनाप्यर्थवादोऽयं द्वयं पंडितमानिनां योगिनोपक्को योगस्य युञ्जतः काय उत्थितैः उपसर्गैर्विहन्येत तत्रायं विहितो विधिः योगधारणया कांश्चिद् आसनैर्धारणान्वितैः तपोमन्त्रौषधैः कांश्चिद् उपसर्गान् विनिर्दहेत् काश्चिन्ममानुध्यानेन नाम संकीर्तनादिभिः योगेश्वरानुवृत्त्या वा हन्यादशुभदाञ्छनैः केचिद् देहमिमं धीराः सुकल्पं वयसि स्थिरं विधाय विविधोपायैरथ युञ्जन्ति सिद्धये नहि तत्कुशलादृत्यं तदायासो ह्यपार्थकः अन्तवत्त्वात् शरीरस्य फलस्यैव वनस्पतेः योगं निषेवतो नित्यं कायश्चेत् कल्पतामियात् तत्श्रद्धान्मतिमान् योगमुत्सृज्य मत्परः योगचर्यामिमां योगी विचरन् मदपाश्रयः नान्तरायैर्विहन्येत निष्प्रहः स्वसुखानुभूः। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां एकादश स्कंधे अष्टाविंशो अध्याय। बोलो वृंदावन बिहारी लाल की जय। अथ एकोनत्रिंशो अध्यायः। श्री उद्धव उवाच सुदुश्चरामिमां मन्ये योगचर्यात्मनात्मनः यथाञ्जसा पुमान् सिद्ध्येत् तन्मे ब्रूह्यञ्जसाच्युत प्रायसः पुण्डरीकाक्ष युञ्जन्तो योगिनो मनः विसीदन्त्य समाधानान् मनोनिग्रहकर्षिताः अथात आनन्ददुघं पदाम्बुजं हंसाहस्रैरन्नर अरविन्दलोचन अथात आनन्ददुघं पदाम्बुजं हंसाहस्रैरन्नरविन्दलोचन सुखं नु विश्वेश्वर योगकर्मभिर्त्वन्माययामि विहिता न मानिनः किं चित्रमच्युत तवैतदशेषबन्धो किं चित्रमच्युत तवैतदशेषबन्धो दासेष्वनन्ये शरणेषु यदात्मसात्वं यो रोचयत् सह मृगैः स्वयमीश्वराणां श्रीमत्किरीटतटपीडितपादपीठः तं त्वाखिलात्मदयितेश्वरम् आश्रितानां सर्वार्थदं स्वकृतविद विसृजेत् को वा भजेत् किमपि विस्मृतेऽनुभूत्यै किं वा भवेन्न तौ पादरजोजुषां नः नैवोपयन्ति पचितिं कवयस्तवेश ब्रह्मायुषापि कृतमृद्धं मुदः स्मरन्तः यो अन्तर्वहिस्तनुभृताम् अशुभं विधुन्वन् न आचार्य चैत्य वपुषा स्वगतिं व्यनक्ति। श्री शुक उवाच
इति उद्धवेनात्यनुरक्तचेतसा पृष्टो जगत्क्रीडनकः स्वशक्तिभिः गृहीतमूर्तित्रय ईश्वरेश्वरो जगाद सप्रेमनोहरस्मितः। जगाद सप्रेम मनोहरस्मितः। श्री भगवान् उवाच हन्त ते कथयिष्यामि मम धर्मान् सुमङ्गलान् यान् श्रद्धयाचरन्मर्त्यो मृत्युं जयति दुर्जयं कुर्यात् सर्वाणि कर्माणि मदर्थं सनकैः स्मरन् मय्यार्पितमनश्चित्तो मद्धर्मात्ममनोरतिः देशान् पुण्यानाश्रयेत् मद्भक्तैः साधुभिः श्रुतान् देवासुरमनुष्येषु मद्भक्ताचरितानि च पृथक् सत्रेण वा मह्यं पर्वयात्रा महोत्सवान् कारयेत् गीतनित्राद्यैर्महाराज विभूतिभिः मामेव सर्वभूतेषु बहिरन्तरपावृतम् ईक्षेतात्मनि चात्मानं यथा कमलाशयः इति सर्वाणि भूतानि मद्भावेन महाद्युते सभाजयन्मन्यमानो ज्ञानं केवलमाश्रितः ब्राह्मणे पुलकसे स्तेने ब्रह्मण्यर्के स्फुलिङ्गिके अक्रूरे क्रूरके चैव समुद्रक पंडितो मतः नरेष्वभीक्षणं मदभावं पुंसो भावयतो चिरात् स्पर्धासूया तिरस्कारा साहंकारा वियन्तिः। विसृज्य स्मयमानान् श्वान्दृशं व्रीडां च दैहिकीं प्रणमेद दण्डवद्भूमा वाश्वचण्डालगोखरं यावत् सर्वेषु भूतेषु मद्भावो नोपजायते तावदेवमुपासीत वाङ्मनः कायवृत्तिभिः सर्वं ब्रह्मात्मकं तस्य विद्यया आत्मनिशया परिपश्यन्नुपरमेत सर्वतो मुक्तसंशयः अयं हि सर्वकल्पानां सदृचीनो मतो मम मद्भावः सर्वभूतेषु मनोवाक्कायवृत्तिभिः नह्यङ्गोपक्रमे ध्वंसो मद्धर्मस्योद्धवान्वपि मया व्यवसितः सम्यक् निर्गुणत्वादनाशिषः यो यो मयि परे धर्मः कल्प्यते निष्फलाय चेत् तदा यासो निरर्थः स्यात् भयादेर्वशत्तम एषा बुद्धिमतां बुद्धिर्मनीषा च मनीषिणां यत् सत्यं नृतेनेह मर्त्येनाप्नोति मामृतम् एषा ते विहिता कृतश्नो ब्रह्मवादस्य संग्रहः समासव्यासविधिना देवानामपि दुर्गमः अभीक्ष्णशस्ते गदितं ज्ञानं विस्पष्टयुक्तिमत् एतद्विज्ञाय मुच्येत पुरुषो नष्टसंशयः सुविविक्तं तव प्रश्नं मयैतदपि धारयेत् सनातनं ब्रह्म गुह्यं परं ब्रह्मादिगच्छति य एतन्मम भक्तेषु सम्प्रदद्यात् सुपुष्कलं तस्याहं ब्रह्मदायस्य ददाम्यात्मानमात्मना य एतत् समधीत पवित्रं परमं शुचि सपूयेता हरमां ज्ञानदीपेन दर्शयन् य एतत्
श्रद्धया नित्यं व्यग्रः शृणुयान्नरः मयि भक्तिं परां कुर्वन् कर्मभिर्न सबध्यते अपि युद्धव त्वया ब्रह्म सखे संबधारितम् अपि ते विगतो मोहः शोकश्चासौ मनोभवः नैतत्त्वया दाम्भिकाय नास्तिकाय सठाय च अशुश्रूषोर्भक्ताय दुर्विनीताय दीयताम् एतैर्दोषैर्विहीनाय ब्रह्मण्याय प्रियाय च साधवे शुचये ब्रूयात् भक्तिः साक्षुद्रयोषिताम् नैतद्विज्ञाय जिज्ञासुर्ज्ञातव्यं वशिष्यते पीत्वा पीयूषममृतं पातव्यं नावशिष्यते ज्ञाने कर्मणि योगे च वार्तायां दण्डधारणे यावानर्थो नृणां तात तावांस्तेऽहं चतुर्विधः मर्त्यो यदा त्यक्त समस्तकर्मा मर्त्यो यदा त्यक्त समस्तकर्मा निवेदितात्मा विचिकीर्षितो मे तदामृतत्वं प्रतिपद्यमानो मयात्मभूयाय च कल्पते वै। श्री शुक उवाच स एव मां दर्शितयोगमार्गस्तदोत्तमश्लोककवचो निशम्य बद्धाञ्जलिः प्रीत्य उपरुद्धकण्ठो न किञ्चिदूचेषुपरिप्लुताक्षः विष्टव्यचित्तं प्रणयावघूर्णं धैर्येण राजन् बहुमन्यमानः कृताञ्जलिः प्राह यदो प्रवीरं तृष्णा स्पृशंस्तच्चरणारविन्दम्। श्री उद्धव उवाच विद्रावितो मोहमहान्धकारो य आश्रितो मे तव सन्निधानात् विभावशोः किं नु समीपगस्य शीतं तमोभिः प्रभवन्त्यजाद्य प्रत्यर्पितो मे भवतानुकम्पिना वृत्त्याय विज्ञानमयः प्रदीपः हित्वा कृतज्ञस्तव पादमूलं कोऽन्यत्समीयाञ्चरणं त्वदीयं वृक्णश्च मे सुदृढः स्नेहपाशो दासार्हवृष्ण्यन्ध्यकशात्वतेषु प्रसारितः सृष्टिविवृद्धये त्वया स्वमायया ह्यात्मसुबोधहेतिना नमोऽस्तु ते महायोगिन् प्रपन्नम् अनुशाधि मां यथा त्वच्चरणाम्भोजे रतिः स्याद् अनपायिनी। श्री भगवान् उवाच गच्छोद्भव मयादिष्टो बदर्याख्यं ममाश्रमं तत्र मत्पादतीर्थोदे स्नानोपस्पर्शनैः शुचिः इक्षयालकनन्दाया विधूता शेषकल्मषः वसानो वल्कलान्यङ्ग वन्यभुक्सुखनिष्प्रहः तितिक्षुर्द्वन्द्वमात्राणां सुशीलः संयतीन्द्रियः शान्तः समाहितधिया ज्ञानविज्ञानसंयुतः मनोनुशिक्षितं यत्ते विविक्तमनुभावयन् मय्यावेशितवाक्चित्तो मद्धर्मनिरतो भव अतिव्रजगतिस्तिस्रो मामेष्यसि ततः परम्। श्री शुक उवाच स एव मुक्तो हरिमेधशोद्धवः प्रदक्षिणं तं परिश्रुत्य पादयोः शिरोनिधाया शुकलाभिरार्द्रधीर्न्यसिञ्चद्वन्द्वपरोऽप्यक्रमे
श्रुतुस्त्यजस्नेह वियोग कातरो न शक्नुवंस्तं परिहातु मातुराः कृच्छ्रन्ययौ मूर्धनि भर्तृपादुके बिभ्रन् नमस्कृत्य ययौ पुनः पुनः ततस्तमन्तर्हृदि सन्निवेश्य गतो महाभागवतो विशालां यथोपदिष्टां जगदेत बन्धुना तपः समास्थाय हरेर्गाद्गतिं य एतदानन्दसमुद्रसंवृतं ज्ञानामृतं भागवताय भाषितं कृष्णेन योगेश्वरसेविताङ्घ्रिणा सश्रद्धया सेव्यजगत् विमुच्यते भवभयं पहन्तुं ज्ञानविज्ञानसारं दिगंक्रदुपजहरे भृङ्गवद्वेदसारम् अमृतमुद्धितश्चापाय यद्भृत्यवर्गान् पुरुषमृषभमाद्यं कृष्णसंज्ञं नतोऽस्मि। इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां एकादश स्कन्धे 39 अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ 30 अध्यायः। श्रीराजोवाच ततो महाभागवत उद्धवे निर्गते वनं द्वारवत्यां किं करोत् भगवान् भूतभावनः ब्रह्मशापोपसंसृष्टे स्वकुले यादवर्षभः प्रेयसीं सर्वनेत्राणां तनुं सा कथमत्यजत् प्रत्याकृष्टुं नयनम् अबला यत्र लग्नं न सेकुः कर्णाविष्टं न सरति ततो यत् सतामात्मलग्नं यच्छ्रीर्वाचां जनयति रतिं किं नु मानं कवीनां दृष्ट्वा जिष्णोर्युधिरथगतं यच्च तत्साम्यमीयुः। श्री ऋषिरुवाच दिवि भुव्यन्तरिक्षे च महोत्पातान् समुत्थितान् दृष्ट्वासीनान् सुधर्मायां कृष्ण प्राह यदुनिदम् एते घोरा महोत्पाता द्वारवत्यां यं केतवः मुहूर्तमपि न स्थेयम् अत्र नो यदुपुङ्गवाः स्त्रियो बालाश्च वृद्धाश्च शङ्खोद्धारं व्रजन्त्वितः वयं प्रभासं यास्यामो यत्र प्रत्यक्सरस्वती तत्राभिषिच्य शुचये उपोष्य सुसमाहिताः देवताः पूजयिष्यामः स्नपनालेपनार्हणैः ब्राह्मणास्तु महाभागान् कृतस्वस्त्येन वयं गोभूहिरण्यवासोभिर्गजाश्वरथवेश्मभिः गोभूहिरण्यवासोभिर्गजाश्वरथवेश्मभिः विधिरेशह्यारिष्टघनो मङ्गलायनमुत्तमं देवद्विजगवां पूजा भूतेषु परमो भवः इति सर्वे समाकर्णे यदुवृद्धा मधुद्विषः तथेति नौभिरुक्तीर्ये प्रभासं प्रययुरथैः तस्मिन् भगवतादिष्टं यदुदेवेन यादवाः चक्रुः परमया भक्त्या सर्वश्रेयोपबृंहितम् ततस्तस्मिन् महापानं पपुर्मैरेयकं मधु दिष्टभ्रंशितधियो यद्रद्र वैर्भ्रश्यते मतिः महापानाभिमत्तानां वीराणां दृप्तचेतसां कृष्णमायाविमूढानां सङ्घर्षः सुमहानुभूत् युयुधुः क्रोधसंरब्धा बेलायामाततायिनः धनुर्भिरसिभिर्भल्लैर्गदाभिस्तोमरिष्टिभिः
पताकैरथकुञ्जरादिभिः खरोष्ट्रगोभिर्महिषैर्नरैरपि मिथः समेत्याश्वतरैषु दुर्मदान् यहञ्छरैर्दद्भिरिव द्विपावने प्रद्युम्न साम्बौ युधिरूढमत्सरा वक्रूरभोजावनिरुद्धशात्यकी सुभद्रसङ्ग्रामजितौ सुदारुणौ गदौ सुमित्रासुरथौ शमीयतुः अन्ये च ये वै निष्ठोल्मुकादयः सहिष्यजिच्छतजिद्भानुमुख्याः अन्योन्यमासाद्य मदान्धकारिता जघ्नुर्मुकुन्देन विमोहिता वृषं दाशार्हवृष्ण्यन्धकभोज सात्वता मध्वर्बुदा माथुरशूरसेनाः विसर्जनाः ककुराः कुन्तयश्च मिथस्ततस्तेथ विसृज्य सौहृदम् पुत्रा अयुध्यन् पितृभिर्भ्रातृभिश्च स्वश्रियदौहित्रपितृव्यमातुलैः मित्राणि मित्रैः सुहृदा सुहृद्भिर्ज्ञातिस्त्वहन् ज्ञात एव मूढा सरेषु क्षीयमाणेषु भज्यमानेषु धन्वषु शस्त्रेषु क्षीयमाणेषु मुष्टिभिर्जहरुरैरकाः तावज्रकल्पा ह्यभवन् परिघामुष्टिना भृताः जघनुर्द्विषस्तैः कृष्णेन वार्यमाणास्तुतं च ते प्रत्यनीकं मन्यमाना बलभद्रं च मोहिताः हन्तुं कृतधियो राजन् न आपन्ना आततायिनः अथ तावपि संक्रुद्धा उद्यम्य कुरु नन्दन एरकामुष्टिपरिघौ चरन्तौ जघ्नतुर्युधे ब्रह्मशापोपसृष्टानां कृष्णमायावृतात्मनां स्पर्धा क्रोधः क्षयं निन्ये वैणवोऽग्निर्यथावनम् एवं नष्टेषु सर्वेषु कुलेषु स्वेषु केशवः अवतारितो भुवो भार इति मेने विशेषितः रामः समुद्रवेलायां योगमास्थाय पौरुषं तत्याज लोकं मानुष्यं संयोजात्मानमात्मनि रामनिर्याणमालोक्य भगवान् देवकी सुतः निशशादधरोपस्थे तूष्णीमासाद्य पिप्पलम् बिभ्रच्चतुर्भुजं रूपं भ्राजिष्णुप्रभया स्वया दिशो वितिमिराः कुर्वन् विधूम इव पावकः श्रीवत्साङ्कं घनश्यामं तप्तहाटकवर्चसं कौशेयाम्बरयुग्मेन परिवीतं सुमङ्गलं सुन्दरस्मितवक्त्राब्जं नीलकुन्तलमण्डितं पुण्डरीकाभिरामाक्षं स्फुरन्मकरकुण्डलं कटिसूत्रब्रह्मसूत्र किरीटकटकाङ्गदैः हारनूपुरमुद्राभिः कौस्तुभेन विराजितं वनमालापरिताङ्गं मूर्तिमद्भिर्निजायुधैः कृत्वोरौ दक्षिणे पादम् आसीनं पङ्कजारुणं मुसलावशेषायाः खण्डकृत्येषु लुब्धको जरा मृगास्याकारं तच्चरणं विव्याधमृगशङ्कया चतुर्भुजं तं पुरुषं दृष्ट्वा सकृत्किल्बिषः भीतः पपात शिरसा पादयोर्षुरद्विषः अजानता कृतमिदं पापेन मधुसूदन क्षन्तुमर्हसि पापस्य उतं श्लोकमे नघ यस्यानुस्मरणं नृणां
अज्ञानध्वान्तनाशनं वदन्ति तस्य ते विष्णु मया साधु कृतं प्रभो तन्मासु जहि वैकुण्ठं पाप्मानं मृगलुब्धकं यथा पुनरहं त्वेवं न कुर्यां सदतिक्रमं यस्यात्मयोगरचितं न विदुर्विरिञ्चो रुद्रादयोश्च तनयाः पतयो गिरां ये त्वन्मायया पिहित द्रष्ट एतदञ्जः किं तस्य ते वयं सद्गतयो गृणीमः। श्री भगवान उवाच मा भैर्जरे त्वमुत्तिष्ठ काम एष क्रतो हि मे याहि त्वं मदनुज्ञातः स्वर्गं सुकृतिनां पदम् इत्यादिष्टो भगवता कृष्णेनेच्छा शरीरिणा त्रिः परिक्रम्य तं नत्वा विमानेन दिवं ययौ तारुकः कृष्णपदवीमन् विच्छन्नधिगम्यतां वायुं तुलसीकामोदम् आघ्रायाभिमुखं ययौ तं तत्प्रतिग्मद्युभिरायुधैर्वृतं यश्वत्थमूले कृतकेतनं पतिं स्नेहप्लुतात्मा निपपात पादयोरथादवप्लुत्य स बाष्पलोचनः अपश्यतश्वच्चरणाम्बुजं प्रभो दृष्टिः प्रणष्टा तमसि प्रविष्टा दिशो न जाने न लभे च शान्तिं यथा निशायां मुडुपे प्रणष्टे इति ब्रुवति सूते वै रथो गरुणलाञ्छनः खमुत्पपात राजेन्द्र शाश्वध्वक्ष उदीक्षितः तमन्वगच्छन् दिव्यानि विष्णुप्रहरणानि च तेनातिविस्मितात्मानं सूतमाह जनार्दनः गच्छ द्वारवतीं सूत ज्ञातीनां निधनं मिथः सङ्कर्षणस्य निर्याणं बन्धुभ्यो ब्रूहि मद्दशाम् द्वारकायां च न स्थेयं भवद्भिश्च स्वबन्धुभिः मया त्यक्तां यदुपुरीं समुद्रः प्लावयिष्यति स्वं स्वं परिग्रहं सर्वे आदाय पितरौ च नः अर्जुनेनाविताः सर्व इन्द्रप्रस्थं गमिष्यथ त्वं तु मद्धर्ममास्थाय ज्ञाननिष्ठ उपेक्षकः मन्माया रचनामेतां विज्ञायोपशमं व्रज इत्युक्तस्तं परिक्रम्य नमस्कृत्य पुनः पुनः तत्पादौ शेषन उपाधाय दुर्मनाः प्रययौ पुरीम् इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां एकादश स्कन्धे 30 अध्यायः। बोलो वृंदावन बिहारी लाल की जय। अथ 31 अध्यायः। श्री शुक उवाच अथ तत्रागमद ब्रह्मा भवान्या च समं भवः महेन्द्र प्रमुखा देवा मुनयः सप्रजेश्वराः पितरः सिद्धगन्धर्वा विद्याधर्महोरगाः चारणा यक्षरक्षांसि किन्नरो किन्नराप्सरसो द्विजाः द्रष्टुकामा भगवतो निर्याणं परमोत्सुकाः गायन्तश्च गृह्णन्तश्च सौरेः कर्माणि जन्म च बभ्रशुः पुष्पवर्षाणि विमानावलिभिर्नभः कुर्वन्तः संकुलं राजन् भक्त्या परमया युताः
भगवान् पितामहं वीक्ष्य विभूतिरात्मनो विभुः संयोज्यात्मनि चात्मानं पद्मनेत्रे न्यमीलयत् लोकाभिरामं स्वतनुं धारणाध्यानमङ्गलं योगधारणयाग्नेयात् दग्ध्वा धामाविशत्स्वकम् दिविदुन्दुभयो नेदुः पेतुः सुमनसश्चखात् सत्यं धर्मो धृतिर्भूमेः कीर्तिः श्रेष्ठानुतं ययुः देवादयो ब्रह्ममुख्या न विशन्तं स्वधामनि अविज्ञातगतिं कृष्णं दद्रशुश्चातिविस्मिताः सौदामन्या यथाकाशे यन्त्या हित्वा भ्रमण्डलं गतिर्न लक्ष्यते मर्त्यैस्तथा कृष्णस्य दैवतैः ब्रह्मरुद्रादयस्ते तु दृष्ट्वा योगगतिं हरेः विस्मितास्तां प्रशंसन्तः स्वं स्वं लोकं ययुस्तदा राजन्परस्य तनुभ्रञ्जन्नाप्ययेह मायाविडम्बन्मवेहि यथा नटस्य सृष्ट्वात्मनेदम् अनुवेश्य बृहत्य चान्ते संहृत्य चात्ममहिमोपरतः स आस्ते मर्तेन यो गुरुसुतं यमलोकनीतं त्वां चानयच्छरणदः परमास्त्रदग्धं जिघ्यन्तकान्तकमपीशं सावनीसः किं स्वावनेश्वरनयन् मृगयुं सदेहं तथापि शेषस्थिति सम्भपाप्ययेष वनन्यहेतुर्यद् शेषशक्तिधृक् नैच्छत् प्रणेतुं वपुरत्र शेषितम् अत्र शेषितं नैच्छत् प्रणेतुं वपुः अत्र शेषितं मर्तेन किं स्वस्थगतिं प्रदर्शयन् य एतां प्रातरुत्थाय कृष्णस्य पदवीं परां प्रयतः कीर्तयेद्भक्त्या तामेवाप्नोयनुत्तमाम् दारुको द्वारकामेत्ये वसुदेवोग्रसेनयोः पतित्वा चरणावस्त्रैरन्यसिञ्चत् कृष्णविच्युतः अच्युतः पतित्वा चरणावस्त्रैर्न्यसिञ्चत् कृष्णविच्युतः कथयामास निधनं प्रश्नेनां कृतस्नसो नृप तच्छ्रुत्वोद्विग्नहृदया जनाः शोकविमूर्छिताः तत्र ईश्वत्वरिता जगमुः कृष्णविश्लेषविह्वलाः व्यशवः शेरते यत्र ज्ञातयो घ्नन्त आननम् देवकी रोहिणी चैव वसुदेवस्तथा श्रुतौ कृष्णरामावपश्यन्तः शोकार्ता विजहुः स्मृतिं प्राणाश्च विजहुस्तत्र भगवद्विरहातुराः उपगुह्य पतिस्तात् चितामारोरुः स्त्रियः रामपत्न्यश्च तद्देहम् उपगुह्याग्निमाविशन् वसुदेवपत्न्यस्तद्गात्रं प्रद्युम्नादीन् हरे इष्णुसाः कृष्णपत्न्यो विशन्नग्निं रुक्मिण्याद्यास्तदात्मिकाः अर्जुनः प्रेयसः सख्युः कृष्णस्य विरहातुरः आत्मानं सान्त्वयामास कृष्णगीतैः सदुक्तिभिः बन्धूनां नष्टगोत्राणाम् अर्जुनः साम्प्रदायिकं हतानां कारयामास यथा वदनुपूर्वशः द्वारकां हरिणां त्यक्तां
प्लावयच्छणात् वर्जयित्वा महाराज श्रीमद्भगवदालयम्। नित्यं सन्निहितस्तत्र भगवान् मधुसूदनः स्मृत्याशेषाशुभहरं सर्वमङ्गलमङ्गलं। स्त्रीबालवृद्धानादाय हतशेषान् धनञ्जयः इन्द्रप्रस्थं समावेश्य वज्रं तत्राभ्यसेचयत्। श्रुत्वा सुहृद्वधं राजन् नर्जुनान्ते पितामहाः त्वां तु वंशधरं कृत्वा जग्मुः सर्वे महापथं। य एतद्देवदेवस्य विष्णोः कर्माणि जन्म च कीर्तयेत् श्रद्धया मर्त्यः सर्वपापैः प्रमुच्यते। इत्थं हरेर्भगवतो रुचिरावतार वीर्याणि बालचरितानि च सन्तमानि। अन्यत्र चेह च श्रुतानि गृह्णन् मनुष्यो भक्तिं परां परमहंस गतौ लभेत। इति श्रीमद्भागवते महापुराणे वैयासिक्याम् अष्टादशसहस्रयां पारमहंस्यां संहितायाम् 11 स्कन्धे 31 अध्यायः। बोलो वृंदावन बिहारी लाल की जय। इत्येकादशः स्कन्धः समाप्तः। हरि ओम तत्सत्। त्वदीयं वस्तु गोविन्दं तुभ्यमेव समर्पयेत्। 11वां स्कन्ध पूरा हो चुका है। 7वें दिवस की कथा चल रही है। अब 12 स्कंद बचा है कल से। त्वदीयं वस्तु गोविन्दं तुभ्यमेव समर्पयेत्। राधे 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 श्री राधे राधे राधे।